श्री गणेशाय नमः। अथ श्री विनायक स्तोत्र। मूषिकवाहन मोदकहस्त चामरकर्ण विलम्बिसूत्र वामन रूप महेश पुत्र विघ्न विनायक पाद नमस्ते विनायकाय नमः। देवदेवसुतं देवं जगद्विघ्नविनायकं हस्तिरूपं महाकायं सूर्यकोटिसमप्रभं वामनं जटिलं कान्तं ह्रस्वग्रीवं महोदरं धूम्रसिन्दूरयुद्गण्डं विकटं प्रकटोत्कटम् एकदन्तं प्रलम्बोष्ठं नागयज्ञोपवीतिनं त्र्यक्षं गजमुखं कृष्णं सुकृतं रक्तवाससं दन्तपाणिं च वरदं ब्रह्मण्यं ब्रह्मचारिणं पुण्यं गणपतिं दिव्यं विघ्नराजं नमाम्यहं। देवं गणपतिं नाथं विश्वस्याग्रे तु गामिनं देवानामधिकं श्रेष्ठं नायकं सुविनायकं नमामि भगवं देवम् अद्भुतं गणनायकं। वक्रतुण्डप्रचण्डाय उग्रतुण्डाय ते नमः। चण्डाय गुरुचण्डाय चण्डचण्डाय ते नमः। मतोन्मत्तप्रमत्ताय नित्यमत्ताय ते नमः। उमासुतं नमस्यामि गंगापुत्राय ते नमः। ओंकाराय वषट्कार स्वाहाकाराय ते नमः। मंत्रमूर्ते महायोगिन् जातवेदे नमो नमः। परशुपाशकहस्ताय गजहस्ताय ते नमः। मेघाय मेघवर्णाय मेघेश्वर नमो नमः। घोराय घोररूपाय घोरघोराय ते नमः। पुराणपूर्वपूज्याय पुरुषाय नमो नमः। मदोत्कट नमस्तेस्तु नमस्ते चण्डविक्रम विनायक नमस्तेस्तु नमस्ते भक्तवत्सल भक्तप्रियाय शान्ताय महातेजस्विने नमः। यज्ञाय यज्ञहोत्रे च यज्ञेशाय नमो नमः। नमस्ते शुक्लभस्मांग शुक्लमालाधराय च मदक्लिन्नकपोलाय गणाधिपतये नमः। रक्तपुष्पप्रियाय च रक्तचन्दनभूषित अग्निहोत्राय शान्ताय अपराजयते नमः। आखुवाहन देवेश एकदन्ताय ते नमः। शूर्पकर्णाय शूराय दीर्घदन्ताय ते नमः। विघ्नं हरतु देवेश शिवपुत्रो विनायकः। जपादस्यैव होमाच्च सन्ध्योपासनस्तथा विप्रो भवति वेदाढ्यः क्षत्रियो विजयी भवेत्। वैश्यो धनसमृद्धः स्यात् शूद्रः पापैः प्रमुच्यते। गर्भिणी जनयेत् पुत्रं कन्या भर्तारमाप्नुयात्। प्रवासी लभते स्थानं बद्धो बन्धात् प्रमुच्यते। इष्टसिद्धिमवाप्नोति पुनात्यासत्तमं कुलं। सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं सर्वकामप्रदं पुंसां पठतां शृणुतामपि। अथ श्री पुरुषोत्तम स्तोत्र। नमस्ते भगवान् देव लोकनाथ जगत्पते क्षीरोदवासिनं देवं शेषभोगानुशायिनं वरं वरेण्यं वरदं कर्तारम् अकृतं प्रभु विश्वेश्वरम् अजं विष्णुं सर्वज्ञम् अपराजितं नीलोत्पलदलश्यामं पुण्डरीकनिवीक्षणं सर्वज्ञं निर्गुणं शान्तं जगद्दातारमव्ययं सर्वलोकविदातारं सर्वलोकसुखावहं पुराणं पुरुषं वेद्यं व्यक्ताव्यक्तं सनातनं परवराणां सृष्टारं लोकनाथं जगद्गुरुं श्रीवत्सोरस्कसंयुक्तं वनमालाविभूषितं पीतवस्त्रं चतुर्बाहुं शङ्खचक्रगदाधरं
हारकेयूरसंयुक्तं मुक्ताङ्गदधारिणं सर्वलक्षणसम्पूर्णं सर्वेन्द्रियविवर्जितं कूटस्थम् अचलं सूक्ष्मं ज्योतिरूपसनातनं भावाभावं विनिर्मुक्तं व्यापिनं प्रकृतिः परं नमस्यामि जगन्नाथम् ईश्वरं सुखदं प्रभुम् इत्येवं धर्मराजस्तु पुरन्याक्रोधसन्निधौ स्तुत्वा नानाविधैः स्तोत्रैः प्रणामम् अकरोत्तदा। अथ श्री सर्वोत्तम स्तोत्र। प्राकृतधर्मानाश्रयं प्राकृत निखिलधर्मरूपमिति निगमप्रतिपाद्यं यत्तच्छुद्धं साकृतसतौमि कलिकालतमश्छन्न दृष्टित्वा विदुषामपि सम्प्रत्ययविषयस्तस्य माहात्म्यं समभूद्भुवि दयया निजमाहात्म्यं करिष्यन् प्रकटं हरिः वाण्या यदा तदा स्वास्यं प्रादुर्भूतं चकारहि तदुक्तमपि दुर्बोधं सुबोधं स्याद्यथा तथा तन्नामाष्टोत्तरशतं प्रवक्ष्याम्यखिलाघहृत् ऋषिरग्निकुमारस्तु नाम्नां छन्दो जगत्यसौ श्रीकृष्णास्यं देवता च बीजं कारुणिकः प्रभुः विनियोगो भक्तियोग प्रतिबन्धं विनाशने कृष्णाधरामृतास्वाद सिद्धिरत्र न संशयः आनन्दः परमानन्दः श्रीकृष्णस्यं कृपानिधिः दैवोद्धारप्रयत्नात्मा स्मृतिमात्रार्तिनाशनः श्रीभागवतगूढार्थ प्रकाशनपरायणः साकारब्रह्मवादैक स्थापको वेदपारगः मायावादनिराकर्ता सर्ववादनिरासकृत् भक्तिमार्गाब्जमार्तण्डः स्त्रीशूद्राद्युदधृतिक्षमः अङ्गीकृत एव गोपीश वल्लभीकृतमानवः अङ्गीकृतौ समर्यादो महाकारुणिको विभुः अदेयदानदक्षश्च महोदारचरित्रवान् प्राकृतानुकृतिव्याज मोहितासुरमानुषः वैश्वानरो वल्लभाख्यः सद्रूपो हितकृत्सतां जनशिक्षाकृते कृष्ण भक्तिकृन्नोऽखिलेष्टदः सर्वलक्षणसम्पन्नः श्रीकृष्णज्ञानदो गुरुः स्वानन्दतुन्दिलः पद्म दलायतविलोचनः कृपादृग्वृष्टिसंहृष्ट दासदासी प्रियः पतिः रोषदृक्पातसम्प्लुष्ट भक्तद्विडभक्तसेवितः सुखसेव्यो दुराराध्यो दुर्लभान्ध्रिसरोरुहः उग्रप्रतापो वाक्सीधु पूरिताशेषसेवकः श्रीभागवतपीयूष समुद्रमथनक्षमः तत्सारभूतरासस्त्री भावपूरितविग्रहः सान्निध्यं मात्रदत्तश्री कृष्णप्रेमाविमुक्तिदः रासलीलैकतात्पर्यः कृपयैतत्कथाप्रदः विरहानुभवैकार्थ सर्वत्यागोपदेशकः भक्त्याचारोपदेष्टा च कर्ममार्गप्रवर्तकः यागादौ भक्तिमार्गैक साधनत्वोपदेशकः पूर्णानन्दः पूर्णकामो वाक्पतिर्विबुधेश्वरः कृष्णनामसहस्रस्य वक्ता भक्तपरायणः भक्त्याचारोपदेशार्थ नानावाक्यनिरूपकः स्वार्थोज्झिताखिलप्राण प्रियस्तादृशवेष्टितः स्वदासार्थकृताशेष साधनः सर्वशक्तिधृक् भुवि भक्तिप्रचारैक कृतेष्वान्वयकृत्पिता स्ववंशे स्थापिताशेष स्वमाहात्म्यः स्मयापहः पतिव्रता पतिः पार लौहिकैहिकदानकृत् निगूढहृदयोऽनन्य भक्तेषु ज्ञापिताशयः
उपासनादिमार्गाति मुग्धमोहनिवारकः भक्तिमार्गे सर्वमार्ग वैलक्षण्यानुभूतिकृत् पृथक् शरणमार्गोपदेष्टा श्रीकृष्णहार्दवित् प्रतिक्षणनिकुञ्जंस्थ लीलारससुपूरितः तत्कथाक्षिप्तचित्तस्त द्विस्मृतन्यो व्रजप्रियः प्रियव्रजस्थितिः पुष्टि लीलाकर्तारः प्रियः भक्तेच्छापूरकः सर्वाज्ञातलीलोतिमोहनः सर्वाशक्तो भक्तमात्रा शक्तः पतितपावनः स्वयशोगानसंहरिष्ठ हृदयाम्भोजविष्टरः यशः पीयूषलहरी लावितान्यरसः परः लीलामृतरसाद्रार्द्री कृताखिलशरीरभृत् गोवर्धनस्थित्युत्साह लीलाप्रेमपूरितः यज्ञभोक्ता यज्ञकर्ता चतुर्वर्गविशारदः सत्यप्रतिज्ञस्त्रिगुणो अतीतो नयविशारदः स्वकीर्तिवर्धनस्तत्त्व सूत्रभाष्यप्रदर्शकः मायावादाख्यतूलाग्निर्ब्रह्मवादनिरूपकः अप्राकृताखिलाकल्प भूषितः सहजस्मितः त्रिलोकीभूषणं भूमि भाग्यं सहजसुन्दरः अशेषभक्तसम्प्रार्थ्य चरणाब्जरजोधनः इत्यानन्दनिधिः प्रोक्तां नाम्नाम् अष्टोत्तरं शतं श्रद्धाविशुद्धबुद्धिर्यः पठत्यनुदिनं जनः स तदेकमनः सिद्धि मुक्तां प्राप्नोत्यसंशयम् तदप्राप्तौ वृथा मोक्षस्तदप्तौ तद्गतार्थता अतः सर्वोत्तमं स्तोत्रं जप्यं कृष्णरसार्थिभिः। अथ श्री हनुमद् रक्षा स्तोत्रम्। प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा रक्षामि मां पठेत् प्राज्ञः श्रद्धाभक्तिसमन्वितः शिरो मे हनुमान् पातु भालं पवननन्दनः आञ्जनेयो दृशौ पातु रामचन्द्रप्रियश्रुति घ्राणं पातु महावीरो मुखं लक्ष्मणप्राणदः जिह्वां मनोजवः पातु कण्ठं पातु जितेन्द्रियः स्कन्धौ महाबली पातु भुजौ सङ्कटमोचनः करौ विश्वम्भरः पातु हृदयं सर्वशक्तिमान् मध्यं पातु महातेजः नाभिं सागरलङ्घनः रामदूतः कटी पातु शक्तिनी राक्षसेन्द्रजित् ऊरुपुच्छबलः पातु भीमगर्वापहारकः जानुनी श्रीप्रदः पातु जङ्घे लङ्काप्रदाहकः पादौ श्रीरामभक्तश्च सूर्यमण्डलभक्षकः हनुमान् पातु मे कायं मकरध्वजजन्मदः एतां रुद्रबलोपेतां रक्षां यः सुकृती पठेत् स दीर्घायु सुखी पुत्री बलवान् बुद्धिमान् भवेत्। श्रीविनायक पुरुषोत्तम हनुमद्देवार्पणमस्तु। अथ श्री विनायक स्तोत्र। मूषिकवाहनमोदकहस्त चामरकर्णविलम्बिसूत्र वामनरूपमहेशपुत्र विघ्नविनायक पादनमस्ते। विनायकाय नमः। देवदेवसुतं देवं जगद्विघ्नविनायकं हस्तिरूपं महाकायं सूर्यकोटिसमप्रभं वामनं जटिलं कान्तं ह्रस्वग्रीवं महोदरं धूम्रसिन्दूरयुद्गण्डं विकटं प्रकटोत्कटम् एकदन्तं प्रलम्बोष्ठं नागयज्ञोपवीतिनं त्र्यक्षं गजमुखं कृष्णं सुकृतं रक्तवाससं दन्तपाणिं च वरदं ब्रह्मण्यं ब्रह्मचारिणं
पुण्यं गणपतिं दिव्यं विघ्नराजं नमाम्यहं देवं गणपतिं नाथं विश्वस्याग्रे तु गामिनं देवानामधिकं श्रेष्ठं नायकं सुविनायकं नमामि भगवं देवम् अद्भुतं गणनायकं वक्रतुण्डप्रचण्डाय उग्रतुण्डाय ते नमः चण्डाय गुरुचण्डाय चण्डचण्डाय ते नमः मतोन्मत्तप्रमत्ताय नित्यमत्ताय ते नमः उमासुतं नमस्यामि गंगापुत्राय ते नमः ओंकाराय वषट्कार स्वाहाकाराय ते नमः मंत्रमूर्ते महायोगिन् जातवेदे नमो नमः परशुपाशकहस्ताय गजहस्ताय ते नमः मेघाय मेघवर्णाय मेघेश्वर नमो नमः घोराय घोररूपाय घोरघोराय ते नमः पुराणपूर्वपूज्याय पुरुषाय नमो नमः मदोत्कट नमस्तेस्तु नमस्ते चण्डविक्रम विनायक नमस्तेस्तु नमस्ते भक्तवत्सल भक्तप्रियाय शान्ताय महातेजस्विने नमः यज्ञाय यज्ञहोत्रे च यज्ञेशाय नमो नमः नमस्ते शुक्लभस्मांग शुक्लमालाधराय च मदक्लिन्नकपोलाय गणाधिपतये नमः रक्तपुष्पप्रियाय च रक्तचन्दनभूषित अग्निहोत्राय शान्ताय अपराजयते नमः आखुवाहन देवेश एकदन्ताय ते नमः शूर्पकर्णाय शूराय दीर्घदन्ताय ते नमः विघ्नं हरतु देवेश शिवपुत्रो विनायकः जपादस्यैव होमाच्च सन्ध्योपासनस्तथा विप्रो भवति वेदाढ्यः क्षत्रियो विजयी भवेत् वैश्यो धनसमृद्धः स्यात् शूद्रः पापैः प्रमुच्यते गर्भिणी जनयेत् पुत्रं कन्या भर्तारमाप्नुयात् प्रवासी लभते स्थानं बद्धो बन्धात् प्रमुच्यते इष्टसिद्धिमवाप्नोति पुनात्यासत्तमं कुलं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं सर्वकामप्रदं पुंसां पठतां शृणुतामपि। अथ श्री पुरुषोत्तम स्तोत्रम्। नमस्ते भगवान् देव लोकनाथ जगत्पते क्षीरोदवासिनं देवं शेषभोगानुशायिनं वरं वरेण्यं वरदं कर्तारम् अकृतं प्रभु विश्वेश्वरम् अजं विष्णुं सर्वज्ञम् अपराजितं नीलोत्पलदलश्यामं पुण्डरीकनिवीक्षणं सर्वज्ञं निर्गुणं शान्तं जगद्दातारमव्ययं सर्वलोकविदातारं सर्वलोकसुखावहं पुराणं पुरुषं वेद्यं व्यक्ताव्यक्तं सनातनं परवराणां सृष्टारं लोकनाथं जगद्गुरुं श्रीवत्सोरस्कसंयुक्तं वनमालाविभूषितं पीतवस्त्रं चतुर्बाहुं शङ्खचक्रगदाधरं हारकेयूरसंयुक्तं मुक्ताङ्गदधारिणं सर्वलक्षणसम्पूर्णं सर्वेन्द्रियविवर्जितं कूटस्थम् अचलं सूक्ष्मं ज्योतिरूपसनातनं भावाभावं विनिर्मुक्तं व्यापिनं प्रकृतिः परं नमस्यामि जगन्नाथम् ईश्वरं सुखदं प्रभुम् इत्येवं धर्मराजस्तु पुरन्याक्रोधसन्निधौ स्तुत्वा नानाविधैः स्तोत्रैः प्रणामम् अकरोत्तदा। अथ श्री सर्वोत्तम स्तोत्रम्। प्राकृतधर्मानाश्रयं प्राकृत निखिलधर्मरूपमिति निगमप्रतिपाद्यं यत्तच्छुद्धं साकृतसतौमि कलिकालतमश्छन्न दृष्टित्वा विदुषामपि सम्प्रत्ययविषयस्तस्य माहात्म्यं समभूद्भुवि दयया निजमाहात्म्यं करिष्यन् प्रकटं हरिः
वाण्या यदा तदा स्वास्यं प्रादुर्भूतं चकारहि तदुक्तमपि दुर्बोधं सुबोधं स्याद्यथा तथा तन्नामाष्टोत्तरशतं प्रवक्ष्याम्यखिलाघहृत् ऋषिरग्निकुमारस्तु नाम्नां छन्दो जगत्यसौ श्रीकृष्णास्यं देवता च बीजं कारुणिकः प्रभुः विनियोगो भक्तियोग प्रतिबन्धं विनाशने कृष्णाधरामृतास्वाद सिद्धिरत्र न संशयः आनन्दः परमानन्दः श्रीकृष्णस्यं कृपानिधिः दैवोद्धारप्रयत्नात्मा स्मृतिमात्रार्तिनाशनः श्रीभागवतगूढार्थ प्रकाशनपरायणः साकारब्रह्मवादैक स्थापको वेदपारगः मायावादनिराकर्ता सर्ववादनिरासकृत् भक्तिमार्गाब्जमार्तण्डः स्त्रीशूद्राद्युदधृतिक्षमः अङ्गीकृत एव गोपीश वल्लभीकृतमानवः अङ्गीकृतौ समर्यादो महाकारुणिको विभुः अदेयदानदक्षश्च महोदारचरित्रवान् प्राकृतानुकृतिव्याज मोहितासुरमानुषः वैश्वानरो वल्लभाख्यः सद्रूपोहितकृत्सतां जनशिक्षाकृते कृष्ण भक्तिकृन्नोऽखिलेष्टदः सर्वलक्षणसम्पन्नः श्रीकृष्णज्ञानदो गुरुः स्वानन्दतुन्दिलः पद्म दलायत विलोचनः कृपादृग्वृष्टिसंहृष्ट दासदासी प्रियः पतिः रोषदृक्पात संप्लुष्ट भक्तद्विडभक्तसेवितः सुखसेव्यो दुराराध्यो दुर्लभान्ध्रिसरोरुहः उग्रप्रतापो वाक्सीधु पूरिताशेषसेवकः श्रीभागवतपीयूष समुद्रमथनक्षमः तत्सारभूतराशस्त्री भावपूरितविग्रहः सान्निध्यं मात्र दत्तश्री कृष्णप्रेमा विमुक्तिदः रासलीलैकतात्पर्यः कृपयैतत्कथाप्रदः विरहानुभवैकार्थ सर्वत्यागोपदेशकः भक्त्याचारोपदेष्टा च कर्ममार्गप्रवर्तकः यागादौ भक्तिमार्गैक साधनत्वोपदेशकः पूर्णानन्दः पूर्णकामो वाक्पतिर्विबुधेश्वरः कृष्णनामसहस्रस्य वक्ता भक्तपरायणः भक्त्याचारोपदेशार्थ नानावाक्यनिरूपकः स्वार्थोज्झिताखिलप्राण प्रियस्तादृशवेष्टितः स्वदासार्थकृताशेष साधनः सर्वशक्तिधृक् भुवि भक्तिप्रचारैक कृतेष्वान्वयकृत्पिता स्ववंशे स्थापिताशेष स्वमाहात्म्यः स्मयापहः पतिव्रता पतिः पार लौहिकैहिकदानकृत् निगूढहृदयोऽनन्य भक्तेषु ज्ञापिताशयः उपासनादिमार्गाति मुग्धमोहनिवारकः भक्तिमार्गे सर्वमार्ग वैलक्षण्यानुभूतिकृत् पृथक् शरणमार्गोपदेष्टा श्रीकृष्णहार्दवित् प्रतिक्षणनिकुञ्जं स्थ लीलारससुपूरितः तत्कथाक्षिप्तचित्तस्त द्विस्मृतन्यो व्रजप्रियः प्रियव्रजस्थितिः पुष्टि लीलाकर्तारः प्रियः भक्तेच्छापूरकः सर्वाज्ञातलीलोतिमोहनः सर्वाशक्तो भक्तमात्रा शक्तः पतितपावनः स्वयशोगानसंहरिष्ठ हृदयाम्भोजविष्टरः यशः पीयूषलहरी लावितान्यरसः परः लीलामृतरसाद्रार्द्री कृताखिलशरीरभृत् गोवर्धनस्थित्युत्साह लीलाप्रेमपूरितः यज्ञभोक्ता यज्ञकर्ता चतुर्वर्गविशारदः सत्यप्रतिज्ञस्त्रिगुणो अतीतो नयविशारदः
स्वकीर्तिवर्धनस्तत्त्व सूत्रभाष्य प्रदर्शकः मायावादाख्यतूलाग्निर्ब्रह्मवाद निरूपकः अप्राकृताखिलाकल्प भूषितः सहजस्मितः त्रिलोकीभूषणं भूमि भाग्यं सहज सुन्दरः अशेष भक्त संप्रार्थ्य चरणाब्जरजोधनः इत्यानन्दनिधिः प्रोक्तां नाम्नाम् अष्टोत्तरं शतं श्रद्धा विशुद्ध बुद्धिर्यः पठत्यनुदिनं जनः स तदेकमनः सिद्धि मुक्तां प्राप्नोत्य संशयम् तदप्राप्तौ वृथा मोक्षस्तदप्तौ तद्गतार्थता अतः सर्वोत्तमं स्तोत्रं जप्यं कृष्णरसार्थिभिः। अथ श्री हनुमद् रक्षा स्तोत्रम्। प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा रक्षामि मां पठेत् प्राज्ञः श्रद्धाभक्तिसमन्वितः। शिरो मे हनुमान् पातु भालं पवननन्दनः आञ्जनेयो दृशौ पातु रामचन्द्रप्रियश्रुति घ्राणं पातु महावीरो मुखं लक्ष्मणप्राणदः जिह्वां मनोजवः पातु कण्ठं पातु जितेन्द्रियः स्कन्धौ महाबली पातु भुजौ सङ्कटमोचनः करौ विश्वम्भरः पातु हृदयं सर्वशक्तिमान् मध्यं पातु महातेजः नाभिं सागरलङ्घनः रामदूतः कटी पातु शक्तिनी राक्षसेन्द्रजित् ऊरू पुच्छबलः पातु भीमगर्वापहारकः जानुनी श्रीप्रदः पातु जङ्घे लङ्काप्रदाहकः पादौ श्रीरामभक्तश्च सूर्यमण्डलभक्षकः हनुमान् पातु मे कायं मकरध्वजजन्मदः एतां रुद्रबलोपेतां रक्षां यः सुकृती पठेत् स दीर्घायु सुखी पुत्री बलवान् बुद्धिमान् भवेत्। श्री विनायक पुरुषोत्तम हनुमद्देवार्पणमस्तु। अथ श्री विनायक स्तोत्र। मूषिकवाहन मोदकहस्त चामरकर्णविलम्बिसूत्र वामन रूप महेश पुत्र विघ्न विनायक पाद नमस्ते विनायकाय नमः। देवदेव सुतं देवं जगद्विघ्न विनायकं हस्तिरूपं महाकायं सूर्यकोटिसमप्रभं वामनं जटिलं कान्तं ह्रस्वग्रीवं महोदरं धूम्रसिन्दूरयुद्गण्डं विकटं प्रकटोत्कटम् एकदन्तं प्रलम्बोष्ठं नागयज्ञोपवीतिनं त्र्यक्षं गजमुखं कृष्णं सुकृतं रक्तवाससं दन्तपाणिं च वरदं ब्रह्मण्यं ब्रह्मचारिणं पुण्यं गणपतिं दिव्यं विघ्नराजं नमाम्यहं। देवं गणपतिं नाथं विश्वस्याग्रे तु गामिनं देवानामधिकं श्रेष्ठं नायकं सुविनायकं नमामि भगवं देवम् अद्भुतं गणनायकं। वक्रतुण्डप्रचण्डाय उग्रतुण्डाय ते नमः चण्डाय गुरुचण्डाय चण्डचण्डाय ते नमः मतोन्मत्तप्रमत्ताय नित्यमत्ताय ते नमः उमासुतं नमस्यामि गङ्गापुत्राय ते नमः ओङ्काराय वषट्कार स्वाहाकाराय ते नमः मन्त्रमूर्ते महायोगिन् जातवेदे नमो नमः परशुपाशकहस्ताय गजहस्ताय ते नमः मेघाय मेघवर्णाय मेघेश्वर नमो नमः घोराय घोररूपाय घोरघोराय ते नमः पुराणपूर्वपूज्याय पुरुषाय नमो नमः मदोत्कट नमस्तेस्तु नमस्ते चण्डविक्रम विनायक नमस्तेस्तु नमस्ते भक्तवत्सल भक्तप्रियाय शान्ताय
महातेजस्विने नमः। यज्ञाय यज्ञहोत्रे च यज्ञेशाय नमो नमः। नमस्ते शुक्लभस्मांग शुक्लमालाधराय च मदक्लिन्नकपोलाय गणाधिपतये नमः। रक्तपुष्पप्रियाय च रक्तचन्दनभूषित अग्निहोत्राय शान्ताय अपराजयते नमः। आखुवाहन देवेश एकदन्ताय ते नमः। शूर्पकर्णाय शूराय दीर्घदन्ताय ते नमः। विघ्नं हरतु देवेश शिवपुत्रो विनायकः। जपादस्यैव होमाच्च सन्ध्योपासनस्तथा विप्रो भवति वेदाढ्यः। क्षत्रियो विजयी भवेत् वैश्यो धनसमृद्धः स्यात्। शूद्रः पापैः प्रमुच्यते गर्भिणी जनयेत् पुत्रं कन्या भर्तारमाप्नुयात्। प्रवासी लभते स्थानं बद्धो बन्धात् प्रमुच्यते। इष्टसिद्धिमवाप्नोति पुनात्यासत्तमं कुलं। सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं सर्वकामप्रदं पुंसां पठतां शृणुतामपि। अथ श्री पुरुषोत्तम स्तोत्रम्। नमस्ते भगवान् देव लोकनाथ जगत्पते। क्षीरोदवासिनं देवं शेषभोगानुशायिनं वरं वरेण्यं वरदं कर्तारम् अकृतं प्रभु। विश्वेश्वरम् अजं विष्णुं सर्वज्ञम् अपराजितं नीलोत्पलदलश्यामं पुण्डरीकनिवीक्षणं सर्वज्ञं निर्गुणं शान्तं जगद्दातारमव्ययं सर्वलोकविदातारं सर्वलोकसुखावहं पुराणं पुरुषं वेद्यं व्यक्ताव्यक्तं सनातनं परवराणां सृष्टारां लोकनाथं जगद्गुरुं श्रीवत्सोरस्कसंयुक्तं वनमालाविभूषितं पीतवस्त्रं चतुर्बाहुं शङ्खचक्रगदाधरं हारकेयूरसंयुक्तं मुक्ताङ्गदधारिणं सर्वलक्षणसम्पूर्णं सर्वेन्द्रियविवर्जितं कूटस्थम् अचलं सूक्ष्मं ज्योतिरूपसनातनं भावाभावं विनिर्मुक्तं व्यापिनं प्रकृतिः परं नमस्यामि जगन्नाथं ईश्वरं सुखदं प्रभुम्। इत्येवं धर्मराजस्तु पुरन्याक्रोधसन्निधौ स्तुत्वा नानाविधैः स्तोत्रैः प्रणामम् अकरोत्तदा। अथ श्री सर्वोत्तम स्तोत्रम्। प्राकृतधर्मानाश्रयं प्राकृत निखिलधर्मरूपमिति निगमप्रतिपाद्यं यत्तच्छुद्धं साकृतसतौमि। कलिकालतमश्छन्न दृष्टित्वा विदुषामपि सम्प्रत्ययविषयस्तस्य माहात्म्यं समभूद्भुवि। दयया निजमाहात्म्यं करिष्यन् प्रकटं हरिः वाण्या यदा तदा स्वास्यं प्रादुर्भूतं चकारहि। तदुक्तमपि दुर्बोधं सुबोधं स्याद्यथा तथा तन्नामाष्टोत्तरशतं प्रवक्ष्याम्यखिलाघहृत्। ऋषिरग्निकुमारस्तु नाम्नां छन्दो जगत्यसौ श्रीकृष्णास्यं देवता च बीजं कारुणिकः प्रभुः। विनियोगो भक्तियोग प्रतिबन्धं विनाशने कृष्णाधरामृतास्वाद सिद्धिरत्र न संशयः। आनन्दः परमानन्दः श्रीकृष्णस्यं कृपानिधिः दैवोद्धारप्रयत्नात्मा स्मृतिमात्रार्तिनाशनः श्रीभागवतगूढार्थ प्रकाशनपरायणः साकारब्रह्मवादैक स्थापको वेदपारगः मायावादनिराकर्ता सर्ववादनिरासकृत् भक्तिमार्गाब्जमार्तण्डः स्त्रीशूद्राद्युदधृतिक्षमः अङ्गीकृत एव गोपीश वल्लभीकृतमानवः अङ्गीकृतौ समर्यादो महाकारुणिको विभुः
अदेयदान दक्षश्च महोदार चरित्रवान् प्राकृतानुकृतिव्याज मोहितासुरमानुषः वैश्वानरो वल्लभाख्यः सद्रूपो हितकृत्सतां जनशिक्षाकृते कृष्ण भक्तिकृन्नोऽखिलेष्टदः सर्वलक्षणसम्पन्नः श्रीकृष्णज्ञानदो गुरुः स्वानन्दतुन्दिलः पद्म दलायत विलोचनः कृपादृग्वृष्टिसंहृष्ट दासदासी प्रियः पतिः रोषदृक्पात संप्लुष्ट भक्तद्विडभक्तसेवितः सुखसेव्यो दुराराध्यो दुर्लभान्ध्रिसरोरुहः उग्रप्रतापो वाक्सीधु पूरिताशेषसेवकः श्रीभागवत पीयूष समुद्रमथनक्षमः तत्सारभूतराशस्त्री भावपूरितविग्रहः सान्निध्यं मात्र दत्तश्री कृष्ण प्रेमा विमुक्तिदः रासलीलैकतात्पर्यः कृपयैतत्कथाप्रदः विरहानुभवैकार्थ सर्वत्यागोपदेशकः भक्त्याचारोपदेष्टा च कर्ममार्गप्रवर्तकः यागादौ भक्तिमार्गैक साधनत्वोपदेशकः पूर्णानन्दः पूर्णकामो वाक्पतिर्विबुधेश्वरः कृष्णनाम सहस्रस्य वक्ता भक्तपरायणः भक्त्याचारोपदेशार्थ नानावाक्यनिरूपकः स्वार्थोज्झिताखिलप्राण प्रियस्तादृशवेष्टितः स्वदासार्थकृताशेष साधनः सर्वशक्तिधृक् भुवि भक्तिप्रचारैक कृतेष्वान्वयकृत्पिता स्ववंशे स्थापिताशेष स्वमाहात्म्यः स्मयापहः पतिव्रता पतिः पार लौहिकैहिकदानकृत् निगूढहृदयोऽनन्य भक्तेषु ज्ञापिताशयः उपासनादिमार्गाति मुग्धमोहनिवारकः भक्तिमार्गे सर्वमार्ग वैलक्षण्यानुभूतिकृत् पृथक् शरणमार्गोपदेष्टा श्रीकृष्णहार्दवित् प्रतिक्षणनिकुञ्जंस्थ लीलारससुपूरितः तत्कथाक्षिप्तचित्तस्त द्विस्मृतन्यो व्रजप्रियः प्रियव्रजस्थितिः पुष्टि लीलाकर्तारः प्रियः भक्तेच्छापूरकः सर्वाज्ञातलीलोतिमोहनः सर्वाशक्तो भक्तमात्रा शक्तः पतितपावनः स्वयशोगानसंहरिष्ठ हृदयाम्भोजविष्टरः यशः पीयूषलहरी लावितान्यरसः परः लीलामृतरसाद्रार्द्री कृताखिलशरीरभृत् गोवर्धनस्थित्युत्साह लीलाप्रेमपूरितः यज्ञभोक्ता यज्ञकर्ता चतुर्वर्गविशारदः सत्यप्रतिज्ञस्त्रिगुणो अतीतो नयविशारदः स्वकीर्तिवर्धनस्तत्त्व सूत्रभाष्यप्रदर्शकः मायावादाख्यतूलाग्निर्ब्रह्मवादनिरूपकः अप्राकृताखिलाकल्प भूषितः सहजस्मितः त्रिलोकीभूषणं भूमि भाग्यं सहजसुन्दरः अशेषभक्तसम्प्रार्थ्य चरणाब्जरजोधनः इत्यानन्दनिधिः प्रोक्तां नाम्नाम् अष्टोत्तरं शतं श्रद्धाविशुद्धबुद्धिर्यः पठत्यनुदिनं जनः स तदेकमनः सिद्धि मुक्तां प्राप्नोत्यसंशयम् तदप्राप्तौ वृथा मोक्षस्तदप्तौ तद्गतार्थता अतः सर्वोत्तमं स्तोत्रं जप्यं कृष्णरसार्थिभिः। अथ श्री हनुमद् रक्षा स्तोत्रम्। प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा रक्षामि मां पठेत् प्राज्ञः श्रद्धाभक्तिसमन्वितः। शिरो मे हनुमान् पातु भालं पवननन्दनः आञ्जनेयो दृशौ पातु रामचन्द्रप्रियश्रुति घ्राणं पातु महावीरो मुखं लक्ष्मणप्राणदः जिह्वां मनोजवः पातु
कंठं पातु जितेन्द्रियः स्कन्धौ महाबली पातु भुजौ संकटमोचनः करौ विश्वम्भरः पातु हृदयं सर्वशक्तिमान् मध्यं पातु महातेजः नाभिं सागरलङ्घनः रामदूतः कटी पातु शक्तिनी राक्षसेन्द्रजित् ऊरू पुच्छबलः पातु भीमगर्वापहारकः जानुनी श्रीप्रदः पातु जङ्घे लङ्काप्रदाहकः पादौ श्रीरामभक्तश्च सूर्यमण्डलभक्षकः हनुमान् पातु मे कायं मकरध्वजजन्मदः एतां रुद्रबलोपेतां रक्षां यः सुकृती पठेत् स दीर्घायु सुखी पुत्री बलवान् बुद्धिमान् भवेत्। श्री विनायक पुरुषोत्तम हनुमद्देवार्पणमस्तु। अथ श्री विनायक स्तोत्र। मूषिकवाहन मोदकहस्त चामरकर्ण विलम्बिसूत्र वामन रूप महेशपुत्र विघ्न विनायक पाद नमस्ते। विनायकाय नमः। देवदेवसुतं देवं जगद्विघ्नविनायकं हस्तिरूपं महाकायं सूर्यकोटिसमप्रभं वामनं जटिलं कान्तं ह्रस्वग्रीवं महोदरं धूम्रसिन्दूरयुद्गण्डं विकटं प्रकटोत्कटम् एकदन्तं प्रलम्बोष्ठं नागयज्ञोपवीतिनं त्र्यक्षं गजमुखं कृष्णं सुकृतं रक्तवाससं दन्तपाणिं च वरदं ब्रह्मण्यं ब्रह्मचारिणं पुण्यं गणपतिं दिव्यं विघ्नराजं नमाम्यहं। देवं गणपतिं नाथं विश्वस्याग्रेतुगामिनं देवानामधिकं श्रेष्ठं नायकं सुविनायकं नमामि भगवं देवम् अद्भुतं गणनायकं। वक्रतुण्डप्रचण्डाय उग्रतुण्डाय ते नमः। चण्डाय गुरुचण्डाय चण्डचण्डाय ते नमः। मतोन्मत्तप्रमत्ताय नित्यमत्ताय ते नमः। उमासुतं नमस्यामि गंगापुत्राय ते नमः। ओंकाराय वषट्कार स्वाहाकाराय ते नमः। मंत्रमूर्ते महायोगिन् जातवेदे नमो नमः। परशुपाशकहस्ताय गजहस्ताय ते नमः। मेघाय मेघवर्णाय मेघेश्वर नमो नमः। घोराय घोररूपाय घोरघोराय ते नमः। पुराणपूर्वपूज्याय पुरुषाय नमो नमः। मदोत्कट नमस्तेस्तु नमस्ते चण्डविक्रम विनायक नमस्तेस्तु नमस्ते भक्तवत्सल भक्तप्रियाय शान्ताय महातेजस्विने नमः। यज्ञाय यज्ञहोत्रे च यज्ञेशाय नमो नमः। नमस्ते शुक्लभस्मांग शुक्लमालाधराय च मदक्लिन्नकपोलाय गणाधिपतये नमः। रक्तपुष्पप्रियाय च रक्तचन्दनभूषित अग्निहोत्राय शान्ताय अपराजयते नमः। आखुवाहन देवेश एकदन्ताय ते नमः। शूर्पकर्णाय शूराय दीर्घदन्ताय ते नमः। विघ्नं हरतु देवेश शिवपुत्रो विनायकः। जपादस्यैव होमाच्च सन्ध्योपासनस्तथा विप्रो भवति वेदाढ्यः क्षत्रियो विजयी भवेत्। वैश्यो धनसमृद्धः स्यात् शूद्रः पापैः प्रमुच्यते। गर्भिणी जनयेत् पुत्रं कन्या भर्तारमाप्नुयात्। प्रवासी लभते स्थानं बद्धो बन्धात् प्रमुच्यते। इष्टसिद्धिमवाप्नोति पुनात्यासत्तमं कुलं। सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं सर्वकामप्रदं पुंसां पठतां शृणुतामपि। अथ श्री पुरुषोत्तम स्तोत्र।
नमस्ते भगवान् देव लोकनाथ जगत्पते क्षीरोदवासिनं देवं शेषभोगानुशायिनं वरं वरेण्यं वरदं कर्तारम् अकृतं प्रभु विश्वेश्वरम् अजं विष्णुं सर्वज्ञम् अपराजितं नीलोत्पलदलश्यामं पुण्डरीकनिवीक्षणं सर्वज्ञं निर्गुणं शान्तं जगद्दातारमव्ययं सर्वलोकविदातारं सर्वलोकसुखावहं पुराणं पुरुषं वेद्यं व्यक्ताव्यक्तं सनातनं परवराणां सृष्टारं लोकनाथं जगद्गुरुं श्रीवत्सोरस्कसंयुक्तं वनमालाविभूषितं पीतवस्त्रं चतुर्बाहुं शङ्खचक्रगदाधरं हारकेयूरसंयुक्तं मुक्ताङ्गदधारिणं सर्वलक्षणसम्पूर्णं सर्वेन्द्रियविवर्जितं कूटस्थम् अचलं सूक्ष्मं ज्योतिरूपसनातनं भावाभावं विनिर्मुक्तं व्यापिनं प्रकृतिः परं नमस्यामि जगन्नाथम् ईश्वरं सुखदं प्रभुम् इत्येवं धर्मराजस्तु पुरन्याक्रोधसन्निधौ स्तुत्वा नानाविधैः स्तोत्रैः प्रणामम् अकरोत्तदा। अथ श्री सर्वोत्तम स्तोत्र। प्राकृतधर्मानाश्रयं प्राकृत निखिलधर्मरूपमिति निगमप्रतिपाद्यं यत्तच्छुद्धं साकृतसतौमि कलिकालतमश्छन्न दृष्टित्वा विदुषामपि सम्प्रत्ययविषयस्तस्य माहात्म्यं समभूद्भुवि दयया निजमाहात्म्यं करिष्यन् प्रकटं हरिः वाण्या यदा तदा स्वास्यं प्रादुर्भूतं चकारहि तदुक्तमपि दुर्बोधं सुबोधं स्याद्यथा तथा तन्नामाष्टोत्तरशतं प्रवक्ष्याम्यखिलाघहृत् ऋषिरग्निकुमारस्तु नाम्नां छन्दो जगत्यसौ श्रीकृष्णास्यं देवता च बीजं कारुणिकः प्रभुः विनियोगो भक्तियोग प्रतिबन्धं विनाशने कृष्णाधरामृतास्वाद सिद्धिरत्र न संशयः आनन्दः परमानन्दः श्रीकृष्णस्यं कृपानिधिः दैवोद्धारप्रयत्नात्मा स्मृतिमात्रार्तिनाशनः श्रीभागवतगूढार्थ प्रकाशनपरायणः साकारब्रह्मवादैक स्थापको वेदपारगः मायावादनिराकर्ता सर्ववादनिरासकृत् भक्तिमार्गाब्जमार्तण्डः स्त्रीशूद्राद्युदधृतिक्षमः अङ्गीकृत एव गोपीश वल्लभीकृतमानवः अङ्गीकृतौ समर्यादो महाकारुणिको विभुः अदेयदानदक्षश्च महोदारचरित्रवान् प्राकृतानुकृतिव्याज मोहितासुरमानुषः वैश्वानरो वल्लभाख्यः सद्रूपो हितकृत्सतां जनशिक्षाकृते कृष्ण भक्तिकृन्नोऽखिलेष्टदः सर्वलक्षणसम्पन्नः श्रीकृष्णज्ञानदो गुरुः स्वानन्दतुन्दिलः पद्म दलायतविलोचनः कृपादृग्वृष्टिसंहृष्ट दासदासी प्रियः पतिः रोषदृक्पातसम्प्लुष्ट भक्तद्विडभक्तसेवितः सुखसेव्यो दुराराध्यो दुर्लभान्ध्रिसरोरुहः उग्रप्रतापो वाक्सीधु पूरिताशेषसेवकः श्रीभागवतपीयूष समुद्रमथनक्षमः तत्सारभूतराशस्त्री भावपूरितविग्रहः सान्निध्यं मात्रदत्तश्री कृष्णप्रेमाविमुक्तिदः रासलीलैकतात्पर्यः कृपयैतत्कथाप्रदः विरहानुभवैकार्थ सर्वत्यागोपदेशकः भक्त्याचारोपदेष्टा च कर्ममार्गप्रवर्तकः यागादौ भक्तिमार्गैक साधनत्वोपदेशकः पूर्णानन्दः पूर्णकामो वाक्पतिर्विबुधेश्वरः
कृष्ण नाम सहस्रस्य वक्ता भक्तपरायणः भक्त्याचारोपदेशार्थो नानावाक्यनिरूपकः स्वार्थोज्झिताखिलप्राण प्रियस्तादृशवेष्टितः स्वदासार्थकृताशेष साधनः सर्वशक्तिधृक् भुवि भक्तिप्रचारैक कृतेष्वान्वयकृत्पिता स्ववंशे स्थापिता शेष स्वमाहात्म्यः स्मयापहः पतिव्रता पतिः पार लौहिकैहिकदानकृत् निगूढहृदयोऽनन्य भक्तेषु ज्ञापिताशयः उपासनादिमार्गाति मुग्धमोहनिवारकः भक्तिमार्गे सर्वमार्ग वैलक्षण्यानुभूतिकृत् पृथक् शरणमार्गोपदेष्टा श्रीकृष्णहार्दवित् प्रतिक्षणनिकुञ्जं स्थ लीलारससुपूरितः तत्कथाक्षिप्तचित्तस्त द्विस्मृतन्यो व्रजप्रियः प्रियव्रजस्थितिः पुष्टि लीलाकर्तारः प्रियः भक्तेच्छापूरकः सर्वाज्ञातलीलोतिमोहनः सर्वाशक्तो भक्तमात्रा शक्तः पतितपावनः स्वयशोगानसंहरिष्ठ हृदयाम्भोजविष्टरः यशः पीयूषलहरी लावितान्यरसः परः लीलामृतरसाद्रार्द्री कृताखिलशरीरभृत् गोवर्धनस्थित्युत्साह लीलाप्रेमपूरितः यज्ञभोक्ता यज्ञकर्ता चतुर्वर्गविशारदः सत्यप्रतिज्ञस्त्रिगुणो अतीतो नयविशारदः स्वकीर्तिवर्धनस्तत्त्व सूत्रभाष्यप्रदर्शकः मायावादाख्यतूलाग्निर्ब्रह्मवादनिरूपकः अप्राकृताखिलाकल्प भूषितः सहजस्मितः त्रिलोकीभूषणं भूमि भाग्यं सहजसुन्दरः अशेषभक्तसम्प्रार्थ्य चरणाब्जरजोधनः इत्यानन्दनिधिः प्रोक्तां नाम्नाम् अष्टोत्तरं शतं श्रद्धाविशुद्धबुद्धिर्यः पठत्यनुदिनं जनः स तदेकमनः सिद्धि मुक्तां प्राप्नोत्यसंशयम् तदप्राप्तौ वृथा मोक्षस्तदप्तौ तद्गतार्थता अतः सर्वोत्तमं स्तोत्रं जप्यं कृष्णरसार्थिभिः। अथ श्री हनुमद् रक्षा स्तोत्रम्। प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा रक्षामि मां पठेत् प्राज्ञः श्रद्धाभक्तिसमन्वितः शिरो मे हनुमान् पातु भालं पवननन्दनः आञ्जनेयो दृशौ पातु रामचन्द्रप्रियश्रुति घ्राणं पातु महावीरो मुखं लक्ष्मणप्राणदः जिह्वां मनोजवः पातु कण्ठं पातु जितेन्द्रियः स्कन्धौ महाबली पातु भुजौ सङ्कटमोचनः करौ विश्वम्भरः पातु हृदयं सर्वशक्तिमान् मध्यं पातु महातेजः नाभिं सागरलङ्घनः रामदूतः कटी पातु शक्तिनी राक्षसेन्द्रजित् ऊरुपुच्छबलः पातु भीमगर्वापहारकः जानुनी श्रीप्रदः पातु जङ्घे लङ्काप्रदाहकः पादौ श्रीरामभक्तश्च सूर्यमण्डलभक्षकः हनुमान् पातु मे कायं मकरध्वजजन्मदः एतां रुद्रबलोपेतां रक्षां यः सुकृती पठेत् स दीर्घायु सुखी पुत्री बलवान् बुद्धिमान् भवेत्। श्रीविनायक पुरुषोत्तम हनुमद्देवार्पणमस्तु। अथ श्री विनायक स्तोत्र। मूषिकवाहनमोदकहस्त चामरकर्णविलम्बिसूत्र वामनरूपमहेशपुत्र विघ्नविनायक पादनमस्ते। विनायकाय नमः।
देवदेवसुतं देवं जगद्विघ्नविनायकं हस्तिरूपं महाकायं सूर्यकोटिसमप्रभं वामनं जटिलं कान्तं ह्रस्वग्रीवं महोदरं धूम्रसिन्दूरयुद्गण्डं विकटं प्रकटोत्कटम् एकदन्तं प्रलम्बोष्ठं नागयज्ञोपवीतिनं त्र्यक्षं गजमुखं कृष्णं सुकृतं रक्तवाससं दन्तपाणिं च वरदं ब्रह्मण्यं ब्रह्मचारिणं पुण्यं गणपतिं दिव्यं विघ्नराजं नमाम्यहं देवं गणपतिं नाथं विश्वस्याग्रे तु गामिनं देवानामधिकं श्रेष्ठं नायकं सुविनायकं नमामि भगवं देवम् अद्भुतं गणनायकं वक्रतुण्डप्रचण्डाय उग्रतुण्डाय ते नमः चण्डाय गुरुचण्डाय चण्डचण्डाय ते नमः मतोन्मत्तप्रमत्ताय नित्यमत्ताय ते नमः उमासुतं नमस्यामि गंगापुत्राय ते नमः ओंकाराय वषट्कार स्वाहाकाराय ते नमः मंत्रमूर्ते महायोगिन् जातवेदे नमो नमः परशुपाशकहस्ताय गजहस्ताय ते नमः मेघाय मेघवर्णाय मेघेश्वर नमो नमः घोराय घोररूपाय घोरघोराय ते नमः पुराणपूर्वपूज्याय पुरुषाय नमो नमः मदोत्कट नमस्तेस्तु नमस्ते चण्डविक्रम विनायक नमस्तेस्तु नमस्ते भक्तवत्सल भक्तप्रियाय शान्ताय महातेजस्विने नमः यज्ञाय यज्ञहोत्रे च यज्ञेशाय नमो नमः नमस्ते शुक्लभस्मांग शुक्लमालाधराय च मदक्लिन्नकपोलाय गणाधिपतये नमः रक्तपुष्पप्रियाय च रक्तचन्दनभूषित अग्निहोत्राय शान्ताय अपराजयते नमः आखुवाहन देवेश एकदन्ताय ते नमः शूर्पकर्णाय शूराय दीर्घदन्ताय ते नमः विघ्नं हरतु देवेश शिवपुत्रो विनायकः जपादस्यैव होमाच्च सन्ध्योपासनस्तथा विप्रो भवति वेदाढ्यः क्षत्रियो विजयी भवेत् वैश्यो धनसमृद्धः स्यात् शूद्रः पापैः प्रमुच्यते गर्भिणी जनयेत् पुत्रं कन्या भर्तारमाप्नुयात् प्रवासी लभते स्थानं बद्धो बन्धात् प्रमुच्यते इष्टसिद्धिमवाप्नोति पुनात्यासत्तमं कुलं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं सर्वकामप्रदं पुंसां पठतां शृणुतामपि। अथ श्री पुरुषोत्तम स्तोत्रम्। नमस्ते भगवान् देव लोकनाथ जगत्पते क्षीरोदवासिनं देवं शेषभोगानुशायिनं वरं वरेण्यं वरदं कर्तारम् अकृतं प्रभु विश्वेश्वरम् अजं विष्णुं सर्वज्ञम् अपराजितं नीलोत्पलदलश्यामं पुण्डरीकनिवीक्षणं सर्वज्ञं निर्गुणं शान्तं जगद्दातारमव्ययं सर्वलोकविदातारं सर्वलोकसुखावहं पुराणं पुरुषं वेद्यं व्यक्ताव्यक्तं सनातनं परवराणां सृष्टारां लोकनाथं जगद्गुरुं श्रीवत्सोदस्कसंयुक्तं वनमालाविभूषितं पीतवस्त्रं चतुर्बाहुं शङ्खचक्रगदाधरं हारकेयूरसंयुक्तं मुक्ताङ्गदधारिणं सर्वलक्षणसम्पूर्णं सर्वेन्द्रियविवर्जितं कूटस्थम् अचलं सूक्ष्मं ज्योतिरूपसनातनं भावाभावं विनिर्मुक्तं व्यापिनं प्रकृतिः परं नमस्यामि जगन्नाथं ईश्वरं सुखदं प्रभुम् इत्येवं धर्मराजस्तु
पुरन्याक्रोधसन्निधौ स्तुत्वा नानाविधैः स्तोत्रैः प्रणामम् अकरोत्तदा। अथ श्री सर्वोत्तम स्तोत्र। प्राकृत धर्मानाश्रयं प्राकृत निखिल धर्म रूपमिति निगम प्रतिपाद्यं यत्तच्छुद्धं साकृत सतौमि कलिकाल तमश्छन्न दृष्टित्वा विदुषामपि संप्रत्यय विषयस्तस्य माहात्म्यं समभूद्भुवि दयया निज माहात्म्यं करिष्यन् प्रकटं हरिः वाण्या यदा तदा स्वास्यं प्रादुर्भूतं चकारहि तदुक्तमपि दुर्बोधं सुबोधं स्याद्यथा तथा तन्नामाष्टोत्तरशतं प्रवक्ष्याम्यखिलाघहृत् ऋषिरग्निकुमारस्तु नाम्नां छन्दो जगत्यसौ श्रीकृष्णास्यं देवता च बीजं कारुणिकः प्रभुः विनियोगो भक्तियोग प्रतिबन्धं विनाशने कृष्णाधरामृतास्वाद सिद्धिरत्र न संशयः आनन्दः परमानन्दः श्रीकृष्णस्यं कृपानिधिः दैवोद्धार प्रयत्नात्मा स्मृतिमात्रार्तिनाशनः श्रीभागवत गूढार्थ प्रकाशन परायणः साकार ब्रह्मवादैक स्थापको वेद पारगः मायावाद निराकर्ता सर्ववाद निरासकृत भक्तिमार्गाब्ज मार्तण्डः स्त्रीशूद्राद्युदधृतिक्षमः अंगीकृत एव गोपीश वल्लभीकृतमानवः अंगीकृतौ समर्यादो महाकारुणिको विभुः अदेयदान दक्षश्च महोदार चरित्रवान् प्राकृतानुकृतिव्याज मोहितासुरमानुषः वैश्वानरो वल्लभाख्यः सद्रूपो हितकृत्सतां जनशिक्षाकृते कृष्ण भक्तिकृन्नोऽखिलेष्टदः सर्वलक्षणसम्पन्नः श्रीकृष्णज्ञानदो गुरुः स्वानन्दतुन्दिलः पद्म दलायत विलोचनः कृपादृग्वृष्टिसंहृष्ट दासदासी प्रियः पतिः रोषदृक्पात संप्लुष्ट भक्तद्विडभक्तसेवितः सुखसेव्यो दुराराध्यो दुर्लभान्ध्रिसरोरुहः उग्रप्रतापो वाक्सीधु पूरिताशेषसेवकः श्रीभागवत पीयूष समुद्रमथनक्षमः तत्सारभूतराशस्त्री भावपूरितविग्रहः सान्निध्यं मात्र दत्तश्री कृष्ण प्रेमा विमुक्तिदः रासलीलैकतात्पर्यः कृपयैतत्कथाप्रदः विरहानुभवैकार्थ सर्वत्यागोपदेशकः भक्त्याचारोपदेष्टा च कर्ममार्गप्रवर्तकः यागादौ भक्तिमार्गैक साधनत्वोपदेशकः पूर्णानन्दः पूर्णकामो वाक्पतिर्विबुधेश्वरः कृष्णनाम सहस्रस्य वक्ता भक्तपरायणः भक्त्याचारोपदेशार्थ नानावाक्यनिरूपकः स्वार्थोज्झिताखिलप्राण प्रियस्तादृशवेष्टितः स्वदासार्थकृताशेष साधनः सर्वशक्तिधृक् भुवि भक्तिप्रचारैक कृतेष्वान्वयकृत्पिता स्ववंशे स्थापिताशेष स्वमाहात्म्यः स्मयापहः पतिव्रता पतिः पार लौहिकैहिकदानकृत् निगूढहृदयोऽनन्य भक्तेषु ज्ञापिताशयः उपासनादिमार्गाति मुग्धमोहनिवारकः भक्तिमार्गे सर्वमार्ग वैलक्षण्यानुभूतिकृत् पृथक् शरणमार्गोपदेष्टा श्रीकृष्णहार्दवित् प्रतिक्षणनिकुञ्जंस्थ लीलारससुपूरितः तत्कथाक्षिप्तचित्तस्त द्विस्मृतन्यो व्रजप्रियः प्रियव्रजस्थितिः पुष्टि लीलाकर्तारः प्रियः भक्तेच्छापूरकः सर्वाज्ञातलीलोतिमोहनः सर्वाशक्तो भक्तमात्रा शक्तः पतितपावनः
स्वयशोगान् संहरिष्ठ हृदयाम्भोजविष्टरः यशः पीयूषलहरी लावितान्यरसः परः लीलामृतरसाद्रार्द्री कृताखिलशरीरभृत् गोवर्धनस्थित्युत्साह लीलाप्रेमपूरितः यज्ञभोक्ता यज्ञकर्ता चतुर्वर्गविशारदः सत्यप्रतिज्ञस्त्रिगुणो अतीतो नयविशारदः स्वकीर्तिवर्धनस्तत्त्व सूत्रभाष्यप्रदर्शकः मायावादाख्यतूलाग्निर्ब्रह्मवादनिरूपकः अप्राकृताखिलाकल्प भूषितः सहजस्मितः त्रिलोकीभूषणं भूमि भाग्यं सहजसुन्दरः अशेषभक्तसम्प्रार्थ्य चरणाब्जरजोधनः इत्यानन्दनिधिः प्रोक्तां नाम्नाम् अष्टोत्तरं शतं श्रद्धाविशुद्धबुद्धिर्यः पठत्यनुदिनं जनः स तदेकमनः सिद्धि मुक्तां प्राप्नोत्यसंशयम् तदप्राप्तौ वृथा मोक्षस्तदप्तौ तद्गतार्थता अतः सर्वोत्तमं स्तोत्रं जप्यं कृष्णरसार्थिभिः। अथ श्री हनुमद् रक्षा स्तोत्रम्। प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा रक्षामि मां पठेत् प्राज्ञः श्रद्धाभक्तिसमन्वितः शिरो मे हनुमान् पातु भालं पवननन्दनः आञ्जनेयो दृशौ पातु रामचन्द्रप्रियश्रुति घ्राणं पातु महावीरो मुखं लक्ष्मणप्राणदः जिह्वां मनोजवः पातु कण्ठं पातु जितेन्द्रियः स्कन्धौ महाबली पातु भुजौ सङ्कटमोचनः करौ विश्वम्भरः पातु हृदयं सर्वशक्तिमान् मध्यं पातु महातेजः नाभिं सागरलङ्घनः रामदूतः कटी पातु शक्तिनी राक्षसेन्द्रजित् ऊरुपुच्छबलः पातु भीमगर्वापहारकः जानुनी श्रीप्रदः पातु जङ्घे लङ्काप्रदाहकः पादौ श्रीरामभक्तश्च सूर्यमण्डलभक्षकः हनुमान् पातु मे कायं मकरध्वजजन्मदः एतां रुद्रबलोपेतां रक्षां यः सुकृती पठेत् स दीर्घायु सुखी पुत्री बलवान् बुद्धिमान् भवेत्। श्रीविनायक पुरुषोत्तम हनुमद्देवार्पणमस्तु।